श्रीदुर्गायै नमः अध नवमोऽध्यायः उत्तरचरित्रमु निशुम्भवध ध्यानम् ॐ बन्धूककाञ्चननिभं ऋचिराक्षमालां पाशां कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रमर्धाम्बिकेशमनिसं वपुराश्रयामि ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्चाहतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्ययासुरसेनया। सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्ध हन्तुं देवीमुपाययुः आजगामहावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः सरवर्षमतीवोऽग्रं मेघयोरिव वर्षतोः चिच्छेदास्तां क्षरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौ घैरसुरेश्वरौ निशितं खड्गं चर्म चादाय सुप्रभम् अताडयन् सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमं निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गतां कोपाध् मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याध गदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भूमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां शरधस्तद्धात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् जाशब्दं चापि धन मनुषश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजो ततः सिंहो पूरयामास गगनं गां तथैव दिशो दशा ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्व नास्तेतिरोहिताः समशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु सु। शुम्भः कोपं परं ययौ दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ती निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानम् स तदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानसरैर्देवीं काळीं केसरिणं तथा पुनश्च कृत्वा बाहु नाम युतं धनुजेश्वरः चक्रायुधेन दितिच जा, दितिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी दुर्गा चिच्छेदतानि चक्राणि स्वसरैः सायकांश्च तान् ततो निसुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै दैत्यसेना समावृतः तस्यापतयेवासु गदां चिच्छेद चण्डिका खड्गेन सितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतो परः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्यस्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतत् भुवि ततः सिंहश्च खादोऽग्रं दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्ने सुमहासुराः ब्रह्माणि मन्त्रपूतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराहीतुण्डघातेन चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चैन्द्रिहस्ताग्रविमुक्तेन तथा परे केचिद्विने सुरासुराः केचिन्नष्टा महाहवात् भक्तिताश्चापरे काली शिवदूतीमृगाधिपैः केचिद्विने सुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चा परे काली शिवदूतीमृगाधिपैः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये नवमः ॐ तत्सद् हरिः वो